श्रीभुवनेश्वरी स्तोत्रम्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांस बलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्ना सा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्ना सा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्ना सा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या। शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांस बलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्नासा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशी त्रिलोकेशी दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांस बलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा। भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा। उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया। भैरवी भैरवानन्दा दायिनी भैरवात्मिका। ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता। रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता। वसुदानाथरूपा च विश्वनाथ प्रपूजिता। आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा। आनन्दार्णवमग्ना सा राजराजेश्वरी मता। भवानी च भवानन्दा दायिनी भवगेहिनी। सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी। घनश्यामा घनवते महाघननिनादिनी। घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी। त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी। षोडशी त्रिपुरा ब्रह्म दायिनी ब्रह्मदानघा। इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं। यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः। पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती। महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव। त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी। नारायणी जगद्धात्री शिवा विश्वेश्वरी परा। गान्धारी परमा विद्या जगन्मोहनकारिणी। सुरेश्वरी जगन्माता विश्वमोहनकारिणी। भुवनेशी महामाया देवेशी हरवल्लभा। कराला विकटाकारा महाबीजस्वरूपिणी। त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी। माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी। नित्या च निर्मला देवी सर्वमङ्गलकारिणी। सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी। शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका। घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया। सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी। पार्वती तारिणी देवी भीमा भयविनाशिनी। त्रैलोक्यजननी तारा तारिणी तरुणाशमा। भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा। उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया। भैरवी भैरवानन्दा दायिनी भैरवात्मिका। ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता। रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता। वसुदानाथरूपा च विश्वनाथ प्रपूजिता। आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा। आनन्दार्णवमग्ना सा। राजराजेश्वरी मता। भवानी च भवानन्दा दायिनी भवगेहिनी। सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी। घनश्यामा घनवते महाघननिनादिनी। घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी। त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी। षोडशी त्रिपुरा ब्रह्म दायिनी ब्रह्मदानघा। इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं। यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः। पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती। महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव। त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी। नारायणी जगद्धात्री शिवा विश्वेश्वरी परा। गान्धारी परमा विद्या जगन्मोहनकारिणी। सुरेश्वरी जगन्माता विश्वमोहनकारिणी। भुवनेशी महामाया देवेशी हरवल्लभा। कराला विकटाकारा महाबीजस्वरूपिणी। त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी। माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी। नित्या च निर्मला देवी सर्वमङ्गलकारिणी। सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी। शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका। घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया। सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी। पार्वती तारिणी देवी भीमा भयविनाशिनी। त्रैलोक्यजननी तारा तारिणी तरुणाशमा। भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा। उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया। भैरवी भैरवानन्दा दायिनी भैरवात्मिका। ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता। रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता। वसुदानाथरूपा च विश्वनाथ प्रपूजिता। आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा। आनन्दार्णवमग्ना सा राजराजेश्वरी मता। भवानी च भवानन्दा दायिनी भवगेहिनी। सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी। घनश्यामा घनवते महाघननिनादिनी। घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी। त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी। षोडशी त्रिपुरा ब्रह्म दायिनी ब्रह्मदानघा। इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं। यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्नासा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांस बलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्ना सा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि। यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम्। कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले। विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा महाबीजस्वरूपिणी त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी नित्या च निर्मला देवी सर्वमङ्गलकारिणी सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी पार्वती तारिणी देवी भीमा भयविनाशिनी त्रैलोक्यजननी तारा तारिणी तरुणाशमा भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया भैरवी भैरवानन्दा दायिनी भैरवात्मिका ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता वसुदानाथरूपा च विश्वनाथ प्रपूजिता आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा आनन्दार्णवमग्नासा राजराजेश्वरी मता भवानी च भवानन्दा दायिनी भवगेहिनी सुरराजेश्वरी चण्डे प्रचण्डा घोरनादिनी घनश्यामा घनवते महाघननिनादिनी घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी षोडशी त्रिपुरा ब्रह्मा दायिनी ब्रह्मदानघा इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। रहस्यं पार्वतीनाथ वक्त्रा श्रुत्वा च पार्वती महादेवं महेशान मीशमाह महेश्वरी। पार्वत्युवाच त्रिलोकेश जगन्नाथ देवदेव सदाशिव त्वत्प्रसादान् महादेव श्रुतं तन्त्रं पृथग्विधम्। इदानीं वर्तते श्रद्धा गमशास्त्रे ममैव हि यदि प्रसन्नो भगवन् ब्रूह्युपायं महोदयम्। नानातन्त्रे महादेव श्रुतं नानाविधं मतम् कृतार्थास्मि कृतार्थास्मि कृतकार्यास्मि शङ्कर। प्रसन्ने शङ्करे नाथ किं भयं जगतीतले विना शिवप्रसादेन न सिद्ध्यति कदाचन। इदानीं श्रोतुमिच्छामि भुवनाया रहस्यकम्। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं परम्। पठित्वा परमेशानि मन्त्रसिद्धिमवाप्नुयात्। ॐ आद्या श्रीभुवना भव्या भवबन्धविमोचनी नारायणी जगद्धात्री शिवा विश्वेश्वरी परा गान्धारी परमा विद्या जगन्मोहनकारिणी सुरेश्वरी जगन्माता विश्वमोहनकारिणी भुवनेशी महामाया देवेशी हरवल्लभा कराला विकटाकारा। महाबीजस्वरूपिणी। त्रिपुरेशे त्रिलोकेशे दुर्गा त्रिभुवनेश्वरी। माहेश्वरी शिवाराध्या शिवपूज्या सुरेश्वरी। नित्या च निर्मला देवी सर्वमङ्गलकारिणी। सदाशिवप्रिया गौरी सर्वमङ्गलशोभिनी। शिवदा सर्वसौभाग्य दायिनी मङ्गलात्मिका। घोरदंष्ट्रा करालास्या मधुमांसबलिप्रिया। सर्वदुःखहरा चण्डी सर्वमङ्गलकारिणी। पार्वती तारिणी देवी भीमा भयविनाशिनी। त्रैलोक्यजननी तारा तारिणी तरुणाशमा। भक्तिमुक्तिप्रदा भुक्ति प्रदा शङ्करवल्लभा। उमा गौरी प्रिया साध्वी प्रिया च वारुणप्रिया। भैरवी भैरवानन्दा दायिनी भैरवात्मिका। ब्रह्मपूज्या च ब्रह्माणि रुद्राणी रुद्रपूजिता। रुद्रेश्वरी रुद्ररूपा त्रिपुटा त्रिपुरा मता। वसुदानाथरूपा च विश्वनाथ प्रपूजिता। आनन्दरूपिणी श्यामा रघुनाथ वरप्रदा। आनन्दार्णवमग्ना सा राजराजेश्वरी मता। भवानी च भवानन्दा दायिनी भवगेहिनी। सुरराजेश्वरी चण्डी प्रचण्डा घोरनादिनी। घनश्यामा घनवती महाघननिनादिनी। घोरजिह्वा ललज्जिह्वा देवेशी नगनन्दिनी। त्रैलोक्यमोहिनी विश्व मोहिनी विश्वरूपिणी। षोडशी त्रिपुरा ब्रह्म दायिनी ब्रह्मदानघा। इत्येतत् परमं ब्रह्म स्तोत्रं परमकारणं। यः पठेत् परया भक्त्या जीवन्मुक्तः स एव हि। ब्रह्माद्या देवताः सर्वा मुनयस्तन्त्रकोविदाः। पठित्वा परया भक्त्या ब्रह्मसिद्धिमवाप्नुयात्। श्रीमुण्डमालातन्त्रे पार्वतीश्वरसंवादे नवमपटलान्तर्गतं भुवनेश्वरी स्तोत्रम्। श्री भुवनेश्वरी देव्यार्पणमस्तु। ॐ श्री भुवनेश्वर्यै नमः।